आञ्जनेयो महावीरो हनुमान् मारुतात्मजा राक्षसान्तकमहाधीरम् आञ्जनेयं नमाम्यहम्। त्रिविक्रवराह नारसिंह च महायोगी शुभस्वरूपा सर्वदेवता दिव्यरूपम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतो वानरश्रेष्ठः बालार्कसदृशाननम् आञ्जनेयं नमाम्यहम्। विभीषणप्रियङ्करो दशग्रीवकुलान्तका लक्ष्मणप्राणदाताय आञ्जनेयं नमाम्यहम्। कपिसेनानायकश्च भविष्यच्चतुरानना कुमारब्रह्मचारीम् आञ्जनेयं नमाम्यहम्। रामसुग्रीवसन्धानहेतुं महारावणमर्दनान्तं नवव्याकृतिपण्डिताः आञ्जनेयं नमाम्यहम्। गन्धमादनशैलस्थो लङ्कापुरविदाहका सिंहिका प्राणभञ्जकम् आञ्जनेयं नमाम्यहम्। चिरञ्जीवी रामभक्ताः दैत्यकुलविघातः पञ्चवक्त्र महायोगी आञ्जनेयं नमाम्यहम्। महनीयातिघोरमैरावणीयं सकलवानरस्तुतिसन्तोषहृदयं रामलक्ष्मणपूर्वलङ्काभिगमनम् आञ्जनेयं नमाम्यहम्। भक्तपापतिमिर भास्कररूपं साकेतपुरवास सबलसैन्याक्तं दशकण्ठकण्ठनादीक्षम् आञ्जनेयं नमाम्यहम्। पाताललङ्काप्रवेशितधीरं मत्स्यवल्लभधीरमहनीयभीतिं सञ्जीवरायधीरम् आञ्जनेयं नमाम्यहम्। मैरावणकृतमर्मसंयद्यं मैरावणसैन्यमर्धितं महावीरविक्रमधीरम् आञ्जनेयं नमाम्यहम्। आञ्जनेयाष्टकमिदं पुण्यं यः पठेत् स्वामी सन्निधौ सर्वपापविनिर्मुक्तः वैकुण्ठमवाप्नोति।